करारविन्देन पदारविन्दम् खारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटे शयानम् बालं मुकुन्दं मनसा स्मरामि। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। जिह्वे पिबस्वामृतमेतदेव, गोविन्द दामोदर माधवे। सुखं शयाना निलये निजेऽपि, नामानि विष्णोः प्रवदन्ति मर्त्याः। ते निश्चितं तन्मयतां व्रजन्ति, गोविन्द दामोदर माधवे। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। यं प्रव्रजन्तमनुपेतमपेतकृत्यम्, द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः, तं सर्वभूतहृदयं मुनिमानतो। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते, त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। नमस्सर्वेभ्यः भावुकेभ्यः रसिकेभ्यः भागवतेभ्यः सज्जनेभ्यः। श्रीमद्भागवत महापुराणस्य भक्तिरसामृत सिन्धोः आश्रयभूतस्य परमपुरुषस्य लीलाविग्रहवतः श्रीकृष्णस्य साक्षात् वाङ्मयरूपस्य दशमस्कन्धस्य नारायण भट्टतिरि नंबूतिरि विरचित श्रीमन्नारायणीयाख्यस्य महाकाव्यस्य सारांशभूतस्य पठने चिन्तने श्रवणे वयं सर्वे सन्नद्धाः। एतावत्पर्यन्तं पञ्चचत्वारिंशत् दशकानि समाप्तानि। तत्र यदूनाम् आचार्याः ज्योतिषशास्त्रप्रवर्तकाः तपस्विनः गर्गाचार्याः परमात्मा वसुदेवदेवक्योः पुत्रः सन् इदानीं गोकुले यशोदानन्दयोः गृहे लीलां कुर्वन् आस्ते इति विज्ञात्वा
स्व आराध्यस्य परमपुरुषस्य भगवतः साक्षात् दर्शनम् अनेक जन्म तपसः फलम् इति मत्वा अन्यानि सर्वाणि कार्याणि त्यक्त्वा गोकुलं प्रति आगतः। आगताय तस्मै आचार्याय मधुपर्कपूर्वकं स्वागतादिकं विधाय यशोदारोहिण्योः सहितः नन्दः प्रार्थयते, भगवन् अनयोः बालकयोः जातकर्म नामकरण संस्कारो सम्पाद्यताम्। एतदेव अस्माकम् अहोभाग्यम् अनुग्रहश्च। तेषां प्रार्थनाम् ओम इति स्वीकृत्य अत्यन्तं प्रेम्णा औत्सुक्येन कौतूहलेन विश्रम्भेन विस्मयेन सर्वशास्त्रविदपि सः गर्गः आश्चर्यचकितः सन् ब्राह्मे मुहूर्ते एकान्ते गवां निवासस्थाने नाम गोष्ठे रोहिणीतनयस्य यशोदातनयस्य च आदौ जातकर्म संस्कारम् अग्रे नामकरण संस्कारं च अकरोत्। नामकरण संस्कार संदर्भे अत्यन्तं विशिष्टानि वाक्यानि स्वाभिप्राय रूपाणि आचार्यः गर्गः अवदत्। तानि च सर्वाणि वाक्यानि श्रुत्वा चकिताः सर्वे तत्र गोकुलस्थाः यादवाः गोपालाः गोपिकाः। किम् अवदत् सः तद्विषये अस्माकं मित्रं पवनः गत प्रसंगे एव विवरणं श्रोतुम् इष्टवान्। तदानीम् अनुक्तान् अंशान् इदानीं संक्षेपेण वदामि। यदुवंशाचार्यत्वात् सुनिभृतम् इदम् आर्यकार्यमिति कथयन् गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि। यतो हि एषः यदुवंशाचार्यः, अतः नन्दस्य प्रार्थनां स्वीकृत्य पुलकितः गर्गः आदौ तव अग्रजस्य नामानि अकरोत्। भगवन्,
कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे तव नाम नाम रहसि विभो। यदा सः रोहिणीतनयस्य संकर्षणः रामः बलः बलरामः एवं तस्य स्वरूपं गुणान् बलं विज्ञाय नामानि अकरोत्। अत्यन्तं प्रसन्ना सा माता रोहिणी स्वकुमारम् अङ्के कृत्वा आचार्यं नमस्कृत्य इदानीं यशोदातनयस्य कथम् आचार्यः नाम करोति किं नाम करोति इति विस्मयेन चिन्तयति। तदानीम् आचार्यः गर्गः एवं चिन्तयति, कथमस्य नाम कुर्वे, अस्य नाम अहं कथं करोमि। यशोदातनयं स्वाङ्के गृहीत्वा तस्य मुखं समीक्षन् एषः सहस्रनामा, एषः अनन्तनामा, वेदाः सर्वे अस्य महिमानम् अनन्तनामभिः गायन्ति वदन्ति। तेन अत्यन्तं विषण्णः सः गर्गः पुनः भगवत्प्रेरणया एव एकान्ते नाम अकरोत्। तत् किं नाम अकरोत् इत्युक्तौ कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदघकर्षितत्वं वा जगदघकर्षित्वं वा कथयदृशिः कृष्णनामते व्यतनोत्। कर्षणार्थकः कृषधातुः। तेन सह नकारः निषेधार्थे। तर्हि कृष नकार न एवं अक्षरैः सत्तानन्दात्मताम् कृषिर्भूवाचक शब्दः इति शास्त्रवचनं। भूसत्तायाम्, अतः कृष इति सत्तावाचकः। सत्ता कस्य भवति? सतः सत्ता भवति, असतः सत्ता न भवति। न सतो विद्यते भावः न भावो विद्यते सतः। असतः भावः न भवति, सतः अभावः न भवति। सतः भावः एव सत्ता, सतः कार्यमेव सत्ता। अतः सत्तात्मकः परमात्मा सत्तात्मकः सन्
नकारेण निवृत्तिः तर्हि संसारात् निवृत्तिः अज्ञानात् निवृत्तिः दुःखात् निवृत्तिः पापात् निवृत्तिः तेन किं भवति आनन्दरूपः अवशिष्यते या सत्ता सा आनन्दरूपा एव अवशिष्यते एवं आनन्दरूपसत्ता येन शब्देन प्रस्फुटिता स्यात् तादृश शब्दः यशोदातनयस्य नामत्वेन प्रतिष्ठापयति आचार्यो गर्गः श्रीकृष्णस्य विजयोस्तु कृष्ण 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 इति नाम अकरोत् गर्गः तेन नाम्ना परब्रह्म एव लक्षितं भवति संबोधितं भवति सूचितं भवति परब्रह्मवाचक शब्दः कृष्णः तादृशं तस्य नाम कृत्वा अग्रे वदति गर्गः अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्वाम् अप्रकाशयन् पित्रे अन्यानि अपि नामानि वदति ततश्च एतयोः बालयोः सामान्यमानुषो भावः नास्ति अपि तु अतिमानुषा भावाः एतयोः सन्तीति नन्दं प्रति वदति गर्गाचार्यः पुनः अग्रे वदति स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः सः ऋषिवर्यः कृष्णस्य विषये बलरामसहितस्य कृष्णस्य विषये रोहिणी यशोदा सहिताय नन्दाय एवं वदति नंद हे गोपालाः यः तव पुत्रे स्निह्यति ये एनं स्नेहेन प्रेम्णा पश्यन्ति व्यवहरन्ति ते मायिकैः शोकैः पुनः न मुह्यन्ति मायाजनिताः ये दुःखशोकादयः तैः तेषां मोहः न भवति नाम मायास्पर्शः तेषां न भवति ये च पुनः अनेन सह द्रोहं कुर्वन्ति एनं शत्रुत्वेन भावयन्ति द्रोहं कुर्वन्ति ते अवश्यं नश्यन्ति एषः किं करिष्यति अग्रे बहु उत्तमं वर्णयति जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदम् श्रोष्यसि सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरूचे
अस्य श्रीकृष्णस्य विभूतिः महत्त्वम् ऐश्वर्यं कीदृशम् इति सः ऋषिः अवदत्। एषः बहून् दैत्यान् जेष्यति, तेषां नाशं करोति। निजबन्धुलोकम् अमलपदं नेष्यति। स्वबन्धून् सर्वान् ये एनं स्निह्यन्ति तान् सर्वान् मोक्षं प्रति प्रापयति, परमानन्दं प्रयच्छति। गोपराज, श्रोष्यसि सुविमलकीर्तिः अस्य। अस्य उत्तमा कीर्तिः, निर्मला कीर्तिः, जगद्विलक्षणा कीर्तिः त्वं श्रोष्यसि। तेन च परमानन्दं प्राप्स्यसि। अग्रे पुनः गर्गः वदति, अमुनैव सर्वदुर्गं तरितास्थ कृतास्थमत्र तिष्ठध्वम् हरिरेवेत्यनभिलपन् इत्यादि त्वामवर्णयत् स मुनिः। कष्टाः, संकटानि, आपदः पुनः पुनः आगच्छन्ति, सर्वेषां जीवने आगच्छन्ति, अवश्यं भवन्ति। किञ्च यः तव पुत्रम् आश्रित्य जीवति तं प्रति स्नेहं कुर्वन्ति ते सर्वे कष्टेभ्यः, दुःखेभ्यः, आपद्भ्यः मुक्ताः भवन्ति, निश्चिन्ताः भवन्ति, सुखेन जीवन्ति। एषः सर्वोऽपि तव पुत्रस्य महिमा, एतावान् अस्य महिमा। हरिशरणं हरिशरणं हरिशरणं, हरये नमः हरये नमः हरये नमः। हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः। एषः हरति पापानि, हरति संपदः, हरति सुखानि दुःखानि, हरति। अतएव हरिः, अतएव हरः हरति। भक्तेः सिद्धान्तेषु अन्यतमः सिद्धान्तः यः भगवन्तम् आश्रयते त्वमेव शरणं मम इति कृत्वा सर्वार्थेन तं परमात्मानं शरणं गच्छति। यथा आचार्याः उक्तवन्तः, नारायण करुणामय शरणं करवाणि तावकौ चरणौ। तेषां सः सर्वं हरति। यस्याहमनुगृह्णामि हरिष्ये तद्धनं शनैः इति भगवतः प्रतिज्ञा भागवते वारं वारं वयं पश्यामः, शृणुमः। अतः भवन्तः सर्वे निश्चिन्ताः सन्तः सर्वाणि कर्माणि, सर्वान् धर्मान् दूरीकृत्य केवलम् अस्य बालकस्य श्रीकृष्णस्य
शरणं कुर्वन्तु तस्य रक्षणं कुर्वन्तु प्रेम्णा तस्य लालनं पालनं पोषणं प्रीणनं कुर्वन्तु प्रीतः सः मुकुन्दः अवश्यं सर्वेभ्यः मोक्षं प्रयच्छति। एवम् आशीर्भिः सर्वान् अभिनन्द्य आचार्यः गर्गः ततः प्रस्थितः। एवं संक्षेपेण तस्य प्रसङ्गस्य विवरणम् उक्त्वा अद्य वयम् अग्रे चलामः। आगच्छन्तु षट्चत्वारिंशत्तमं दशकं यस्यायमादिमश्लोकः क्रमशः पठामः। अयि देव पुरा किल त्वयि स्वयमुत्थानशये स्तनन्धये अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्धये अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्धये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी। पुनरप्यथ बालकैः समं त्वयि लीला निरते जगत्पते पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्चय वञ्चन क्रुधा तव मृद्भोजनमूचुरर्भकाः फलसञ्चयवञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः फलसञ्चयवञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः। उत्तमम् उत्तमम्। अयिते प्रलया वधौ विभो क्षितितो यादि समस्तभक्षिणः अयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः अयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेदिति भीता जननी चुकोपसा मृदुपाषाणतो रुजा भवेदिति भीता जननी चुकोपसा मृदुपाषाणतो रुजा भवेदिति भीता जननी चुकोपसा पाषाणतो नहीं पाषाणतः चुकोपसा मृदुपाशनतः मृत् उपासनतः ओके भक्षणतः इत्यर्थः। मृदुपाषणतो रुजा भवेदिति भीता जननी चुकोपसा। उत्तमम्। अयि दुर्विनयात्मकत्वया किमु मृत्सा बत वत्स भक्षिता अयि दुर्विनयात्मकत्वया किमु मृत्सा बत वत्स भक्षिता अयि दुर्विनयात्मकत्वया किमु मृत्सा बत वत्स भक्षिता इति मातृगिरं चिरं विभो वितथान् त्वं प्रतिजज्ञिषे हसन् इति मातृगिरं चिरं विभो वितथां त्वं प्रतिजिघ्निषे हसन् इति मातृगिरं चिरं विभो वितथां त्वं प्रतिजघ्निषे हसन्। उत्तमम्। अयिते सकलैर्विनिश्चिते व्यमतिश्चेद्वदनं विदार्यताम् अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् अयि मातृविभर्त्सितो मुखं विकृतत्पद्मनिभं व्यधारयः
इति मातृविभरित्सितो मुखं विकसत्पद्मनिभं व्यदारयः इति मातृविभरित्सितो मुखं विकसत्पद्मनिभं व्यदारयः उत्तमम्। अयि मृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव। अपिमृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव अपिमृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः। पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः उत्तमम्। कुहचिद्वनमं बुधिः क्वचिदभ्रं कुहचिद्रसातलम्। कुहचिद्वनमं बुधिः क्वचिदभ्रं कुहचिद्रसालतं कुहचिद्वनमं बुधिः कचिदभ्रं कुहचिद्रसालतं रसातलं रसालतं काదు रसातलं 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 सप्तपात्रेषु अन्यतमं रसातलं कुहचिद्रसातलं रसातलं। मनुजा धनुजाः क्वचित् सुरा ददृशे किन्न तदा त्वदानने। मनुजा धनुजा क्वचित्सुरा ददृशे किन्न तदा त्वदानने मनुजा धनुजा क्वचित्सुरा ददृशे किन्न तदा त्वदानने। उत्तमम्। कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनम्। कलसाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं कलसाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनम्। वासिनम् इत्यत्र सि कलशाम्बुधिशायनम् इत्यत्र श उभौ भिन्नौ। तत्र कलश शायी अत्र वासी सकारः शकारः उभौ भिन्नौ। स्वपुरश्च निजार्भकात्मकं कतिधात्वां न ददर्श सा मुखे। स्वपुरश्च निजार्भकात्मकं कतिधात्वान्न ददर्श सा मुखे स्वपुरश्च निजार्भकात्मकं कतिधात्वान्न ददर्श सा मुखे। उत्तमम् उत्तमम्। विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः। विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः। अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोत्। अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोत्। अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोत्। उत्तमम्। धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन्। नास्ति अत्र घृतं भोजने धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन् धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन्। स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबालपाहि माम्। स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबालपाहि माम्। स्तनमम्बदिशेत्युपासजन्
भगवन्नद्भुतबाल पाहि माम्। उत्तमम्। एकदा दधिविमाथकारिणीं मातरं समुपसेदिवान् भवान्। एकदा दधिविमाधकारिणीं मातरं समुपसेदिवान् भवान्। एकदा दधिविमाधकारिणीं मातरं समुपसेदिवान् भवान्। तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ। तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ। स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ। उत्तमम् उत्तमम्। अर्धपीतकुचकुडुमले त्वयि स्निग्धहासमधुराननाम्बुजे। अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिश्रुतं धर्तुमाशु जननी जगामते। दुर्धमीशदहने परिश्रुतं धर्तुमाशु जननी जगामते दुग्धमीशदहने परिश्रुतं दत्तुमाशु जननी जगामते। उत्तमम्। शामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा। सामिपीतरसभङ्गसङ्गत क्रोधभारपरिभूतचेतसा सामिपीतरसभङ्गसङ्गत क्रोधभारिपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्तदेवदधिभाजनं त्वया। मन्थदण्डमुपगृह्य पाटितं हन्तदेवदधिभाजनं त्वया मन्थदण्डमुपगृह्य पाटितं दधिभाजनं त्वया। उत्तमम् उत्तमम्। उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता। उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृताम्। उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृताम्। त्वद्यशो विसरवद्ददर्शसा सद्य एव दधिविस्तृतं क्षितौ। वद्यशो विसरवद्ददर्शसा सद्य एव दधिविस्तृतं क्षितौ। त्वद्यशो विसरवद्ददर्शसा सद्य एव दधिविस्तृतं क्षितौ। उत्तमम्। वेदमार्गपरिमार्गितं वृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ। वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ। वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ। तन्ददर्श सुकृतिन्युलूखले दीयमान नवनीतमोतवे। सन्ददर्श सुकृतिन्युलूखले सुकृतिन्युलूखले दीयमाननवनीतमोतवे। सन्ददर्श सुकृतिन्युलूखले दीयमाननवनीतमोतवे। उत्तमम् उत्तमम्। त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशुषा। त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशुषा।
त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रचनामुपाददे रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे उत्तमम् नारायण बन्धुमिच्छति यमेव सज्जनस्तं भवन्तमयि बन्धुमिच्छति बन्धुमिच्छति यमेव सज्जनः तं भवन्तमयि बन्धुमिच्छति बन्धुमिच्छति यमेव सज्जनः त्वं तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रचना गुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षत सा नियुज्य रचना गुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षता सा नियुज्य रचना गुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षता उत्तमम् विस्मितोत्स्मितसखी जने क्षितां स्विन्नसन्न वपुषं निरीक्ष्यताम् विस्मितोऽस्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यताम् विस्मितोऽस्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यताम् क्षम्यतां गुरुजी नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः उत्तमम् हीयतां चिरमुलूखले खले त्यागता भवनमेव सा यदा हीयतां चिरमुलुखले खले त्यागता भवनमेव सा यदा हीयतां चिरमुलुखले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः उत्तमम् यद्यपाशसुगमो भवान् विभो संयतः किमु सपाशयानया లక్ష్మి గారు మీరేనండి రెండు లక్ష్మి గారు यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात् एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात् एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात् अनया लीलया दामोदर इति नाम तस्य प्रसिद्धमासीत् अत एव वदन्ति गोविन्द दामोदर माधवेति अस्तु उत्तमम् अग्रे मुदा सुरौघैस्त्वमुदारसम्मदैः मुदासुरौघैस्त्वमुदारसम्मदैः
मुदासुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः उदीर्य दामोदर इत्यभिष्टुतः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखले लगन् मुदूदरस्वैरमुलूखलेलगन् मृदूदरस्वैरमुलूखलेलगन् अदूरतो द्वौ ककुभावुदैक्षथाः अदूरतो द्वौ ककुभावुदैक्षथाः ककुभावुदैक्षथाः उत्तमम् कुबेरसूनुर्नलकूबराभिधः कुबेरसूनुर्नलकौबराभिदतः कुबेरसूनुर्नलकूबराभितः कुबेरसूनुर्नलकूबराभितः परो मणिग्रीव इति प्रथां गतः परो मणिग्रीव इति प्रथां गतः परो मणिग्रीव इति प्रथां गतः महेशसेवाधिगतश्रियोन्मदौ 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 चिरं किल त्वद्विमुखावखेलताम् चिरं किल त्वद्विमुखावखेलताम् चिरं किल त्वद्विमुखावखेलताम् उत्तमम् सुरापगायां किल तौ मदोत्कटौ सुरापगायां किल तौ मदोत्कटौ सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ सुरापगायद्बहुयौवतावृतौ सुरापगायद्बहुयौव्यतावृतौ विवाससौ केलिपरौ सनारदः विवाससौ केलिपरौ सनारदः विवाससौ केलिपरौ सनारदः भवत्पदैकप्रवणो निरैक्षत भवत्पदैकप्रवणो निरैक्षत भवत्पदैकप्रवणो निरैक्षत उत्तमम् धिया प्रियालोकमुपात्ताससम् भिया प्रियालोकमुपात्तवाससम् भिया प्रियालोकमुपात्तवाससम् पुरो निरीक्ष्यापि मदान्धचेतसौ पुरो निरीक्षापि मदान्धचेतसौ पुरो निरीक्षापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये इमौ भवद्भक्त्युपशान्तिसिद्धये इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् मुनिर्जगौ शान्तिमृते कुतत्सुखम् मुनिर्जगौ शान्तिमृते कुतत्सुखम् उत्तमं नारायण नारायण युवामवाप्तौ ककुभात्मतां चिरम् युवामवाप्तौ ककुभात्मतां चिरम् युवामवाप्तौ ककुभात्मतां चिरम् हरिन्निरीक्ष्याथ पदं स्वमाप्नुतम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहाम् इति ऋतौ तौ भवदीक्षणस्पृहाम् इति ऋतौ तौ भवदीक्षणस्पृहाम् यतौ व्रजान्ते ककुभौ बभूवतुः
गतौ व्रजान्ते ककुभौ बभूवतुः गतौ व्रजान्ते ककुभौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथाविधम् अतन्द्रमिन्द्रद्रुयुगं तथाविधम् अतन्द्रमिन्द्रद्रुयुगं तथाविधम् समेयुषा मन्थरगामिना त्वया समेयुषामन्थरगामिना त्वया समेयुषामन्थरगामिना त्वया चिरायितोलूखलरोधनिर्धुतौ तिरायितो लूकलरोधविद्युतौ तिरायितो लूकलरोधनिद्युतौ चिराय जीर्णपरिपातितौ तरु चिराय जीर्णौ परिपातितौ तरु चिराय जीर्णौ परिपातितौ तरु उत्तमम् अभाजिशाखिद्वितयं यदा त्वया अभाजिशाकिद्वितयं यदा त्वया अभाजिशाकिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा तदैव तद्गर्भतलान्निरेयुषा तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् महात्विषा यक्षयुगेन तत्क्षणात् महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः अभाजि गोविन्द भवानपि स्तवैः अभाजि गोविन्द भवानपि स्तवैः उत्तमम् इहान्यभक्तोऽपि समेष्यतिक्रमात् इहान्यभक्तोऽपि समेष्यति क्रमात् इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ भवन्तमेतौ खलु रुद्रसेवकौ भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ मुनिप्रसादात् भवदङ्घ्रिमागतौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् गतौ वृणानौ खलु भक्तिमुत्तमाम् गतौ वृणानौ खलु भक्तिमुत्तमाम् उत्तमम् ततस्तरूद्धारणदारुणारव ततस्तरुद्धारणदारुणारव ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पाति निगोपमण्डले प्रकम्पि सम्पाति निगोपमण्डले प्रकम्पि सम्पाति निगोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा विलज्जितत्वज्जननी मुखे क्षिणा विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः व्यमोक्षिनन्देन भवान् विमोक्षदः व्यमोक्षिनन्देन भवान् विमोक्षदः उत्तमम् महीरुहोर्मध्यगतो बतार्भकः
महीरुहोर्मध्यगतो बतार्भकः महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरीक्षतोऽधुना हरे प्रभावादपरीक्षतोऽधुना हरे प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् इति ब्रुवाणैर्गमितो गृहं भवान् इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् मरुत्पुराधीश्वर पाहि मां गदात् मरुत्पुराधीश्वर पाहि मां गदात् इति यमलार्जुनभञ्जनवर्णनम् 48 दशकम् हरये नमः हरये नमः हरये नमः ॐ तत्सत् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ तत्सत् सर्वेभ्यः प्रणामाः धन्यवादाः